नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे षष्ठः पाठः। जनवरी मासस्य 25 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारे धात्वर्थप्रकरणस्य परिचयरूपेण धात्वर्थविषये व्याकरण मीमांसा न्यायदर्शनानां सिद्धान्तः संक्षेपेण अस्माभिः अधीतः। तत्र वैयाकरणानां मते फलं व्यापारश्च धात्वर्थः, कर्तृ-कर्म संख्याकालाः तिङर्थाः अथवा आख्यातस्य अर्थः, व्यापार मुख्यविशेष्यकः शाब्दबोधः अर्थात् शाब्दबोधे व्यापारः प्रधानः, फलं व्यापारे विशेषणं, कालः अपि व्यापारे विशेषणं, संख्या कर्तरि विशेषणं, तिङर्थसंख्या तिङर्थे कर्तरि विशेषणं, कर्ता पुनः व्यापारे विशेषणम् इत्येतादृशी स्थितिः व्यापार मुख्यविशेष्यकः शाब्दबोधः इत्युच्यते। यथा चैत्रः पचति इति वाक्यं, तत्र पचति इत्यत्र पच् धातुना विक्लित्तिरूपं फलं तदनुकूलः व्यापारश्च उच्यते। कर्ता चैत्रः पचति इति कर्तरिप्रयोगे कर्ता तस्य एकत्वसंख्या, व्यापारस्य च वर्तमानकालः तिङ् प्रत्ययेन उच्यते। तथा सति विक्लित्तिः व्यापारे अन्वेति विक्लित्यनुकूलः व्यापारः, कालोऽपि व्यापारे अन्वेति वर्तमानकालिकः व्यापारः, कर्ता व्यापारे अन्वेति चैत्राश्रयः व्यापारः, संख्या तु कर्तरि अन्वेति एकत्वसंख्यावच्छिन्नः चैत्रः। एवञ्च विक्लित्यनुकूलः वर्तमानकालिकः एकत्वसंख्यावच्छिन्न चैत्राश्रयः व्यापारः इति शाब्दबोधः। मीमांसा मते तु फलमात्रं धात्वर्थः, भावना संख्या कालश्च आख्यातार्थः अर्थात् फलं धातुना उच्यते, भावना अर्थात् व्यापारः, व्यापारस्यैव भावना इति अपरं नाम, भावना तिङ् प्रत्ययेन उच्यते, संख्या कालौ अपि आख्यातेनैव उच्यते। कर्ता तु साक्षात् नोच्यते, आक्षेपात् लक्षणया वा लभ्यते। भावना अस्ति इत्यतः कर्तारं विना भावना न संभवति इत्यतः आक्षेपात् कर्ता अस्ति इति आक्षिप्यते, अथवा शक्यसम्बन्धो लक्षण इति भावनासम्बद्धः कर्ता लक्षणया लभ्यते इति स्थितिः। तत्रापि भावना मुख्यविशेषकः शाब्दबोधः एव अङ्गीक्रियते। परस्पर अन्वयः समानः, फलं भावनायां, कालः भावनायां, कर्ता अपि भावनायां, संख्या तु कर्तरि। एवञ्च भावना मुख्यविशेष्यकः शाब्दबोधः। तत्र भावनायाः प्राधान्यं, सा च कीदृशी भावना, विक्लित्यनुकूला अथवा विक्लित्तिजनिका भावना, वर्तमानकालिकी भावना, चैत्राश्रया भावना, संख्या कर्तरि अन्वेति इत्यतः एकत्वसंख्यावच्छिन्न चैत्राश्रयिका। एवञ्च विक्लित्यनुकूला वर्तमानकालिकी एकत्वसंख्यावच्छिन्न चैत्राश्रयिका भावना इति शाब्दबोधः चैत्रः पचति इति वाक्यात् भवति मीमांसकानां मते। नैयायिकानां मते तु फलं व्यापारश्च धात्वर्थः इत्यत्र अङ्गीकारः दृश्यते नव्यनैयायिकानां। प्राचीननैयायिकानां मते तु व्यापारमात्रं धात्वर्थः, आख्यातार्थः कृतिः संख्या कालश्च इति नैयायिकमतं। तत्र व्यापारस्य कृतेश्च भेदः दृश्यते। चेतनानिष्ठः अथवा आत्मनिष्ठा कृतिः, शरीरनिष्ठस्तु व्यापारः इति भेदः। सर्वत्र यत्र व्यापारः अर्थात् शरीरे
फुत्कारादिव्यापारः दृश्यते तत्र आत्मनि कृतिरूपः यत्नोऽपि दृश्यते इति तेषां मतम्। कर्ता तु प्रथमान्तपदात् लभ्यते। फलं व्यापारे अन्वेति, कालः वस्तुतः कृतौ अन्वेति, कालः व्यापारः कालश्च कृतौ अन्वेति, संख्या कर्तरि अन्वेति, व्यापारः कृतौ अन्वेति, कृतिश्च कर्तरि अन्वेति इति स्थितिः। अतः प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः नैयायिकसम्मतः। प्रथमान्तार्थः कर्ता, अतः चैत्रः इत्यस्य प्राधान्यम्। कीदृशः चैत्रः? कृतिः एव कर्तरि अन्वेति, कृतिः संख्या च कर्तरि अन्वेति। अतः एकत्वसंख्यावच्छिन्नः चैत्रः कृतिमान् चैत्रः। कीदृशी कृतिः? व्यापारानुकूला कृतिः, वर्तमानकालिकी कृतिः। फलं व्यापारे, अतः विक्लित्यनुकूल व्यापारानुकूल कृतिमान्, विक्लित्यनुकूल व्यापारानुकूल वर्तमानकालिक कृतिमान् एकत्वसंख्यावच्छिन्नः चैत्रः इति चैत्रः पचति इति वाक्यस्य शब्दबोधः नैयायिकमते। इत्येतत्त्रयमपि अस्माभिः दृष्टम्। तत्र कश्चन अभ्यासः दत्तः, कश्चित् वक्तुमिच्छति? अहं पचामि इति वाक्यस्य कीदृशः शाब्दबोधः मतत्रये? उच्चैः। एकत्वसंख्यावच्छिन्नमदाश्रयः, विक्लित्यनुकूलः, वर्तमानकालिकः, व्यापारः इति कस्मिन् मते? इति व्याकरणमते शाब्दबोधः। मीमांसकमते कूला भावना। मीमांसकमते एकत्वसंख्यावच्छिन्नमदाश्रयिका वर्तमानकालिकी विक्लित्यनुकूला अथवा विक्लित्यजनिका भावना इति शाब्दबोधः। नैयायिकमते एकं क्षणं ऋतम्भर, मृदुला वदति, अनन्तरं भवती वदतु। हा, उच्चैः। एकत्वसंख्यावच्छिन्नः अहं, वर्तमान व्यापकृतिमान्, वर्तमानकालिककृतिमान्, व्यापारानुकूल वर्तमानकालिककृतिमान् एकत्वसंख्यावच्छिन्नः। फलस्य कुत्र अन्वयः? विक्लित्यनुकूल व्यापारानुकूल वर्तमानकालिककृतिमान् एकत्वसंख्यावच्छिन्नः अहम् इति नैयायिकमते शाब्दबोधः। द्वितीयं वाक्यमस्ति बालः अगच्छत्। ऋतम्भर। एकत्वसंख्यावच्छिन्न बालाश्रयः भूतकालिकः उत्तरदेशसंयोगानुकूलः व्यापारः। एकत्वसंख्यावच्छिन्न बालाश्रयः भूतकालिकः उत्तरदेशसंयोगानुकूलः व्यापारः इति वैयाकरणमते शाब्दबोधः। मीमांसकमते एकत्वसंख्यावच्छिन्न बालाश्रयिका भूतकालिक उत्तरदेशसंयोगानुकूला भावना। भावना प्रधान, अतः एकत्वसंख्यावच्छिन्न बालाश्रयिका भूतकालिकी उत्तरदेशसंयोगानुकूला भावना इति मीमांसकमते। उत्तरदेशसंयोगानुकूल व्यापारानुकूल
वर्तमानकालिकः भूतकालिकः कृतिमान् एकत्वसंख्यावच्छिन्न चिन्नः बालः उत्तरदेश संयोगानुकूल व्यापारानुकूल भूतकालिक कृतिमान् एकत्वसंख्यावच्छिन्नः बालः इति नैयायिकमते अस्य वाक्यस्य शाब्दबोधः। नैयायिकमते एकत्वसंख्यावच्छिन्न अहम् अथवा एकत्वसंख्यावच्छिन्नः बालः इति वक्तव्यं वा अथवा एकत्वसंख्यावच्छिन्न बालाश्रयः एवं वक्तव्यं? बालः एव प्रधानं, तत्र आश्रयः नास्ति, बालस्यैव प्राधान्यं, प्रथमान्तार्थ मुख्यविशेष्यक शाब्दबोधः, अतः बालः इत्येव न तु बालाश्रयः। अग्रे अन्ये केऽपि वक्तुमिच्छन्ति? तृतीयं वाक्यमस्ति ते खादिष्यन्ति। भानुप्रकाश महोदय। न श्रूयते, मैक् कार्यं न करोति। अस्तु, सः तु पूर्वमेव सर्वं लिखित्वा प्रेषितवान्, अतः सः जानाति इति विश्वासः। अस्तु, अन्ये केऽपि वक्तुमिच्छन्ति? नो चेत् अत्र पश्यामः, तेन लिखितं ते खादिष्यन्ति इत्यत्र व्यापारः, खाद् धातोः फलं गलबिलाधः संयोगः, अतः गलबिलाधः संयोगानुकूलः व्यापारः, भविष्यत्कालिकः, तदाश्रयः, तच्छब्दः अत्र कर्ता, अतः तदाश्रयः, तच्च बहुत्वसंख्यावच्छिन्नम्, अतः बहुत्वसंख्यावच्छिन्न तदाश्रयः, भविष्यत्कालिकः, गलबिलाधः संयोगानुकूलः व्यापारः इति वैयाकरणमते। समानं, बहुत्वसंख्यावच्छिन्न तदाश्रयिका, गलबिलाधः संयोगानुकूला, भविष्यत्कालिकी भावना इति मीमांसकमते। नैयायिकमते तु गलबिलाधः संयोगानुकूल व्यापारानुकूल भविष्यत्कालिककृतिमन्तः बहुत्वसंख्यावच्छिन्नाः ते इति प्रथमान्तार्थ मुख्यविशेषकः शाब्दबोधः नैयायिकमते दृश्यते। इत्थमेव फलानि पतन्ति, बहुत्वसंख्यावच्छिन्न फलाश्रयः, वर्तमानकालिकः, अधोदेशसंयोगानुकूलः व्यापारः, पत् धातोः फलम् अधोदेशसंयोगः, तदनुकूलः व्यापारः। बहुत्वसंख्यावच्छिन्न फलाश्रयिका, अधोदेशसंयोगानुकूला, वर्तमानकालिकी भावना इति मीमांसकमते। अधोदेशसंयोगानुकूल व्यापारानुकूल वर्तमानकालिक कृतिमन्ति, कृतिमान् इति पुंसि, कृतिमत् इति नपुंसके, कृतिमत्, कृतिमती, कृतिमन्ति इति बहुवचने, कृतिमन्ति बहुत्वसंख्यावच्छिन्नानि फलानि इति नैयायिकमते शाब्दबोधः। अभ्यासेन सिद्ध्यति, अतः शाब्दबोधात् न भेतव्यम्। ततः धात्वर्थप्रकरणस्य अध्ययनम् आरब्धम्। तत्र प्रथमा कारिका अस्ति फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः, फले प्रधानं व्यापारः, तिङर्थस्तु विशेषणम्। फलव्यापारयोः धातुः, आश्रयेतु तिङः स्मृताः, फले प्रधानं व्यापारः, तिङर्थः तु विशेषणम् इति चत्वारः अंशाः कारिकायां विद्यन्ते। तत्र धातुरिति अत्र स्मृतः इति वचनविपरिणामेन अन्वयः। कारिकायां स्मृताः इत्यस्ति, तिङः आश्रये स्मृताः, धातुः फलव्यापारयोः स्मृतः,
स्मृताः इति बहुवचने श्रुतस्य शब्दस्य धातुः इति एकवचनान्तेन अन्वये स्मृतः इति एकवचनान्तत्वेनैव अन्वयः सम्भवति। अतः धातुः फलव्यापारयोः स्मृतः आश्रये तु तिङस्मृताः इति वाक्यम्। स्मृताः इत्यत्र कथं स्मृतः? वाचकत्वेन स्मृतः। अतः धातुः फलस्य व्यापारस्य च वाचकः। तिङ् प्रत्ययास्तु आश्रयः। कयोराश्रयः? फलव्यापारयोराश्रयः। फलस्य आश्रयः कर्म, व्यापाराश्रयः कर्ता। संख्याकालश्च अस्त्येव। तत्र तिङः वाचकाः इति। तत्र इदानीं पुनः फले प्रधानं व्यापारः। फलव्यापारयोर्मध्येपि व्यापारस्य प्राधान्यं। तिङर्थास्तु सर्वदा विशेषणीभूताः इति कारिकायाः स्थूलः अर्थः। तत्र प्रतिपदं व्याचष्टे कौण्डभट्टः। फलं नाम किं? लोके यस्य सिद्धिम् उद्दिश्य प्रवृत्तिः भवति तत् फलशब्देन उच्यते। यथा यज्ञस्य फलं स्वर्गः, पाकस्य फलं भोजनम् इत्यादि। किन्तु तादृशं फलं धातुना न उच्यते। अतः तादृशं फलम् अत्र न विवक्षितं। विक्लित्यादि तद्धात्वर्थ वाच्यत्वम् अपेक्ष्यते। अतः तद्धात्वर्थत्वं फलत्वं, फलत्वस्य पारिभाषिकं फलं भवति तद्धात्वर्थविशेषणत्वे सति तद्धात्वर्थत्वं। यत् तद्धात्वर्थः भवति अर्थात् धातुना उच्यते, किञ्च तेन धातुना उक्तस्य अन्यस्य कस्यचित् अर्थस्य विशेषणं भवति। यथा पच् इति धातुना विक्लित्तिः, विक्लित्यनुकूलव्यापारश्च उच्यते। तत्र विक्लित्तिः फलं कथं? तद्धात्वर्थत्वम् अस्ति, पचधात्वर्थत्वम् अस्ति। अपि च पचधात्वर्थभूतः यः व्यापारः तद्विशेषणत्वमपि फले अस्ति। अतः तद्धात्वर्थविशेषणत्वे सति तद्धात्वर्थत्वं फलत्वं। तत्रैव तद्धात्वर्थजन्यत्वे सति अथवा प्रयोज्यत्वे सति इत्यपि लक्षणम् उच्यते। सर्वत्र अर्थस्तु समानः। फलं व्यापारजन्यं, व्यापारप्रयोज्यम् इत्यादि। अतः तादृशं फलमेव अत्र विवक्षितं, तत् विक्लित्यादि। कश्च व्यापारः इत्यग्रे उच्यते। व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया। व्यापारः तस्यैव अपरं नाम भावना इति। तच्च किं? क्रिया। अतः व्यापारः, भावना, क्रिया इत्येतानि सर्वाणि समानार्थकपदानि। तच्च साध्यत्वेन अभिधीयमाना क्रिया। यत्र क्रिया साध्यत्वेन रूपेण उच्यते स एव व्यापारः, धात्वर्थव्यापारः। अत्र साध्यत्वं नाम किं? क्रिया नाम का इत्यादि विषये पुनः अग्रे चर्चा प्रवर्तते। वाक्यपरीये उक्तं यावत् सिद्धम् असिद्धं वा साध्यत्वेन अभिधीयते आश्रितक्रमरूपत्वात् सा क्रियेत्यभिधीयते इति वाक्यपरीये। क्रिया नाम का? सिद्धम् असिद्धं वा, अत्र फलम् अर्थात् क्रियायाः यत् फलं तत् पूर्वमेव निर्वृत्तम् अथवा अनिर्वृत्तं। यथा अपाक्षीत् इत्युक्ते विक्लित्तिः सिद्धा, विक्लित्तिः पूर्वमेव अभूत्, अत एव भूतकालस्य प्रयोगः। यत्र तु पचति इति पाकक्रिया अनुवर्तते अथवा पक्ष्यति, भविष्यत्काले पाकक्रिया भविष्यति, तत्र तु फलम् असिद्धम्। एवं यावत् सिद्धम् असिद्धं वा साध्यत्वेन, साध्यत्वं नाम किम् इति पुनः अग्रे उच्यते। आश्रितक्रमरूपत्वात्, यत्र क्रमिकोत्पत्तिः विवक्ष्यते, अर्थात् द्रव्यं तु सर्वदा सिद्धं भवति, क्रिया तु साध्या, so that which is generated by a time bound, in a time bound manner, where the components are generated gradually. आश्रितक्रमरूपत्वात्, क्रमशः यत्र अवयवानाम् उत्पत्तिः भवति सा एव क्रिया इति वाक्यपदीयस्य मतम् अस्माभिः दृष्टम्। तत्र इदानीम् अग्रे पश्यामः। साध्यक्रिया सिद्धक्रिया इत्येतयोः भेदः अवगन्तव्यः। क्रिया द्विविधा भवति, साध्यक्रिया सिद्धक्रिया इति। तत्र साध्यं सिद्धम् इत्यनेन किं विवक्षितम्?
क्रियान्तर अनपेक्षा साध्या क्रियान्तरं न अपेक्षते that which does not require another kriya for completion of meaning यथा पचति पचति इत्युक्ते सा एव क्रिया तत्र अन्य क्रियायाः अपेक्षा नास्ति क्रियान्तर अनपेक्षा that which does not require another kriya for completion of its meaning is called साध्य क्रिया तिङन्तैः साध्यक्रिया उच्यते यत्र तिङन्तस्य प्रयोगः भवति तत्र साध्यक्रिया अत एव तिङन्तेन वाक्यं समाप्तिमेति तिङन्ते उक्ते क्रियाविषयिणी आकाङ्क्षा न भवति यथा कोऽपि पचति इति यदि प्रयोगं करोति तर्हि आकाङ्क्षा भवति कस्य आकाङ्क्षा भवति कः पचति किं पचति इत्यादि द्रव्यान्तरस्य आकाङ्क्षा एव भवति यदा क्रिया पचति इति क्रिया उच्यते तत्र द्रव्यस्य आकाङ्क्षा विद्यते कः पचति अर्थात् कर्ता कः किं पचति कर्म किं कथं केन पचति कुत्र पचति इत्यादि सर्वापि आकाङ्क्षा द्रव्याकाङ्क्षा okay so the kriya requires karakas or dravyas for completion of meaning किन्तु क्रियान्तराकाङ्क्षा नास्ति अन्या क्रिया नापेक्ष्यते अर्थस्य पूर्त्यै किन्तु क्रियान्तरसापेक्षा सिद्धा कदाचित् क्रिया यथा पाकः पाकः इत्युक्ते कः अर्थः पाकक्रिया इत्येव अर्थः पाकः इति कृदन्तेनापि क्रिया एव उच्यते पचति इत्यत्र या क्रिया सा एव क्रिया पाकः इत्यत्रापि उच्यते पाकः इति भावार्थे घञ् प्रत्ययः यथा रामः इत्यत्र रमधातोः घञ् प्रत्यये रामः तथा पच धातोः घञ् भावार्थके घञ् प्रत्यये पाकः पाकशब्देनापि क्रिया एव उच्यते किन्तु एषा क्रिया क्रियान्तरसापेक्षा केवलं पाकः इत्युक्ते अर्थसमाप्तिः नास्ति तदा किं भवति पाकः किं पाकः भवति पाकः अभवत् पाकः भविष्यति इति क्रियान्तरस्य आकाङ्क्षा उत्पद्यते एदृशी क्रिया सिद्धक्रिया so kriya is of two kinds one is called the sadhya kriya sadhya kriya is a kriya which is complete by itself which does not require a different action for completion of meaning so wherever there is sadhya kriya the akanksha is regarding the dravyas which help to generate the kriya however when we talk of siddha kriya there is again akanksha but the akanksha is not regarding dravyas but it is regarding a kriya so when we say pakaha we don't ask kaha pakaha I mean pakaha is pakaha there is no immediate akanksha of karta the immediate akanksha is of a kriya so when you say pakaha so did it happen will it happen or is it happening so the akanksha is always for a different kriya अतः क्रियान्तर अनपेक्षा साध्यक्रिया क्रियान्तर सापेक्षा सिद्धक्रिया यत्र तिङन्तस्य प्रयोगः भवति तत्र साध्यक्रिया उच्यते अत एव धातुना व्यापारस्तु साध्यत्वेन अभिधीयमाना क्रिया इति उच्यते कृदन्तैस्तु सिद्धक्रिया उच्यते यतः कृदभिहितो भावो द्रव्यवत् प्रकाशते इति भाष्यम् धातुना साध्यक्रिया एव उच्यते सर्वत्र फलव्यापारयोर्धातुः इत्यत्र कीदृशी क्रिया अथवा कीदृशः व्यापारः साध्यरूपः व्यापारः अथवा साध्यक्रिया एव धातुना उच्यते तस्यैव व्यापारः इत्यपि नाम तिङन्ते व्यापारस्य एव प्राधान्यम् अत एव साध्यक्रियायाः भानम् इति वदामः कृदन्ते किं भवति कृदन्ते तु कर्तुः अथवा कर्मणः प्राधान्यम् व्यापारस्य गौणत्वम् you should always remember when we are talking about tingantas and kridantas there is dhatu in both cases so there is vyapara even in case of kridantas however in tingantas vyapara is pradhana in kridanta vyapara is not pradhana dravyam pradhanam kridanteshu sarvada dravyam pradhanam vyaparaha gaunah अत एव सिद्धक्रियायाः भानम् इत्युच्यते तिङन्ते तु व्यापारस्य प्राधान्यं भवति अत एव साध्यक्रिया इत्युच्यते
तत्र भाष्यकारः वदति अस्माभिः पचति इत्यपि उच्यते पाकः इत्यपि उच्यते कः भेदः अस्ति खल्वपि विशेषः तिङभिहितस्य भावस्य कृदभिहितस्य च भावः इत्युक्ते पुनः व्यापारः इत्येव अर्थः तिङभिहितस्य भावस्य तिङन्तेषु यः व्यापारः तस्य कृदभिहितस्य भावस्य कृदन्तेषु यः व्यापारः तस्य च अस्ति विशेषः को विशेषः कृदभिहितो भावो द्रव्यवद् भवति. So when an action is expressed through a kridanta, it behaves like a dravya, not like a kriya. द्रव्यवद् भवति अत एव लिङ्गान्वयः भवति. पाकः यद्यपि यदा पचति इत्यस्ति तत्र व्यापारस्य लिङ्गं नास्ति. पचति इति सः पचति सा पचति तत् पचति सर्वत्रापि लिङ्गभेदः नास्ति. किन्तु पाकः इत्यत्र पुल्लिङ्गे एव प्रयोगः. पक्ववान् पक्ववती पक्ववत् यत्र यत्र कृदन्तस्य प्रयोगः तत्र लिङ्गान्वयः भवति. लिङ्गान्वयः सर्वदा द्रव्ये एव न तु व्यापारे अथवा क्रियायाम्. अत एव कृदभिहितो भावो द्रव्यवद् भवति. द्रव्यं क्रियाभिनिर्वृत्तौ साधनत्वम् उपैति. And a dravya, even though it is kriya by itself, it behaves like a karaka to other kriyas. अत एव क्रियान्तरा आकाङ्क्षा भवति कृदन्तेषु सा च क्रिया सिद्धक्रिया इत्युच्यते. एवञ्च क्रियायां द्वैविध्यं साध्यक्रिया सिद्धक्रिया. यत्र क्रियान्तर अपेक्षा भवति सा सिद्धक्रिया. यत्र क्रियान्तरस्य अपेक्षा नास्ति सा साध्यक्रिया. तिङन्तैः सर्वदा साध्यक्रिया उच्यते कृदन्तैः सिद्धक्रिया उच्यते इति भेदः. अन्तिमं वाक्यं पुनः वदतु इति कश्चित् पृच्छति. द्रव्यं क्रियाभिनिर्वृत्तौ साधनत्वम् उपैति. यदा कृदभिहितः भावः द्रव्यवद् भवति, the action when expressed by kridanta, it behaves like dravya. So as soon as it behaves like a dravya, it is no longer a pure kriya, it becomes a karaka. अत एव पाकः भवति इत्यत्र पाकः कर्ता साधनत्वम् उपैति. Even though paka is actually action, it still behaves like a karta for the different action bhavati. It does become a noun. Yes, that is what it says. But I mean, a noun is a grammatical category. Dravya is actually a padartha. Okay, there is a difference between dravya and namapada. Dravya is a padartha. Noun or namapada is a pada. So namapadas are those which express dravyas. So it does become a namapada, and therefore there is, because it is a dravya. Okay, so that which indicates a dravya or nama padartha is called namapada. So it behaves like a noun, and that is why you have the application of linganvayah bhavati vachananvayah bhavati dravyasya. Kincha kriyanvayah. So you should always remember a dravya is characterized by these three things. Dravyam ityukte sarvada linganvayah bhavati, sankhyanvayah bhavati, kriyanvayah bhavati. Kriyayam na bhavati. Kriyayam linganvayah nasti. Kriya is independent of linga. Sankhyanvayah na bhavati. Kriya tu eka eva. The difference of sankhya which we see in pachati pachanti is not the sankhya of the kriya, it is the sankhya of the karta. अतएव क्रियायां लिंगान्वयः नास्ति, वचनान्वयः नास्ति, क्रियान्वयः अपि नास्ति. So it does not relate to other kriyas. However, a dravya has all these three. It has linganvaya, it has vachananvaya, and it also has kriyanvaya. That is why when we say pakaha, it is a dravya. Therefore, there is pullinga, there is ekavachana. You can say pakaha, you can say pakaha, but you cannot express multiplicity of kriya using a tinganta, because there the kriya is always one. There is no vachananvaya. Okay. अतः द्रव्यं क्रियाभिनिर्वृत्तौ साधनत्वम् उपैति. अयमेव विशेषः. So that is the difference between action as expressed, that is siddha kriya and sadhya kriya. The action as expressed by a kridanta is siddha kriya, and that
which is expressed by tinganta is sadhya kriya. अत्र कश्चित् प्रश्नः द्रव्यम् इत्यस्य आङ्ग्लभाषायां किम् इति. It is any material or substance as opposed to action. Yes, any substance is called dravya. So substance and action are two opposite things. इदानीं पुनः पश्यामः. किमुक्तं मूले व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया न च साध्यत्वेन अभिधाने मानाभावः. धातुना क्रिया साध्यत्वेन रूपेण उच्यते इत्यत्र किं प्रमाणम् इति प्रश्नः. व्यापारः साध्यत्वेन अभिधीयमाना क्रिया इत्युच्यते, तत्र किं प्रमाणम्. धातोक्तः व्यापारः साध्यरूपः इत्यत्र किं प्रमाणम् इति प्रश्नः. Always you should remember the nacha is the style of shastra granthas. Yatra yatra nacha iti arambhah bhavati tatra nakarah ante anveti. Sadhyatvena abhidhane manabhavah iti na ityarthah. So this nacha here is a short sentence. Sometimes it can run for a whole paragraph. Okay, so there is nacha always indicates the beginning of what we call a purva paksha, an objection which is not the siddhanta. So always when he says nacha, not just here, any shastra text you take, whether in Vyakarana or Mimamsa, Nyaya, Vedanta, everywhere nacha indicates the beginning of a purva paksha. Purva pakshasya arambhah nacha ityanena uchyate. Tatogre yad uchyate saha purva pakshaha ityarthah. Purva paksha is an argument which is to be contradicted. Okay, so the purva pakshaha siddhantaha iti paraspara viruddham. Siddhanta is the final conclusion according to the text, whereas purva paksha is an objection which will be answered. Okay. So what is the purva paksha here? Sadhyatvena abhidhane manabhavaha. What is the pramana to say that धातुवाच्यः व्यापारः साध्यत्वेन अभिधीयते इत्यत्र किं प्रमाणम्. प्रमाणं नास्ति. मानं नाम प्रमाणस्य अभावः इति पूर्वपक्षः. न. So that objection will not stand. किमर्थं? प्रमाणं किम् इति दर्शयति. प्रयोगद्वैविध्य व्यापारः धातुना व्यापारः साध्यत्वेन रूपेण उच्यते इत्युक्तं. व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया. साध्यत्वेन उच्यते इत्यत्र किं प्रमाणम्. धातुक्तः व्यापारः साध्यरूपः इत्यत्र किं प्रमाणम् इति प्रश्नः. अतः प्रयोगद्वैविध्यमेव प्रमाणम्. द्विविधाः प्रयोगाः दृश्यन्ते. कथं? पचति पाकः, करोति कृतिः इत्यादौ धात्वर्थ अवगम अविशेषे अपि क्रियान्तराकाङ्क्षा अनाकाङ्क्षयोः दर्शनस्यैव मानत्वात् इति उत्तरं. कः अर्थः? पचति इति प्रयोगः अस्ति, पाकः इत्यपि प्रयोगः अस्ति. पूर्वं यद् दृष्टं तदेव इदानीम् उच्यते. पाकः इति भावार्थे घञ्यप्रत्ययः पच धातोः. एवं करोति इति प्रयोगः अस्ति. कृतिः, करोति इत्येव अर्थः कृतिः इत्यत्रापि, यतोहि भावार्थे क्तिन् इति प्रत्ययः. इदानीम् अनयोः उभयत्र वस्तुतः धातुः समानः. पचति इत्यत्रापि स एव पच धातुः, पाकः इत्यत्रापि स एव पच धातुः. करोति इत्यत्र यः कृ धातुः स एव कृतिः इत्यत्रापि अस्ति. प्रत्ययः अपि भावार्थकः एव. तर्हि उभयोः भेदः अस्ति वा न वा? अस्ति इति ज्ञायते, अनुभवसिद्धम्. पचति इत्यस्य पाकः इत्यस्यापि भेदः अस्ति. कः भेदः? धात्वर्थ अवगम अविशेषेपि. यद्यपि धात्वर्थस्य अवगमे अवबोधने अविशेषः नाम तुल्यत्वं. पचति इत्यत्र यः धातुः स एव पाकः इत्यत्रापि, करोति इत्यत्र यो धातुः स एव कृतिः इत्यत्रापि. अतः धात्वर्थस्य अवगमे अविशेषः. विशेषः नाम भेदः, अविशेषः नाम भेदः नास्ति. तुल्यत्वे अपि क्रियान्तर आकाङ्क्षा अनाकाङ्क्षयोः दर्शनम् अस्ति. क्रियान्तर आकाङ्क्षा कुत्र अस्ति?
कृदन्तस्य प्रयोगे पाकः इत्युक्ते भवति भविष्यति इत्यादि क्रियान्तरस्य आकांक्षा दृश्यते क्रियान्तर अनाकांक्षा तु तिङन्तप्रयोगे दृश्यते एवं भेदः दृश्यते यत्र धात्वर्थस्य प्राधान्यं तत्र क्रियान्तर अनाकांक्षा यत्र प्रत्ययार्थस्य अथवा द्रव्यस्य प्राधान्यं तत्र क्रियान्तर आकांक्षा दृश्यते अतः द्विविधः प्रयोगः दृश्यते इत्यनेनैव ज्ञायते भेदः अस्ति किं धातुना यः व्यापारः उच्यते तत्र क्रियान्तर अनाकांक्षा अनुभवसिद्धा सा एव साध्यक्रिया न च साध्यत्वेन अभिधाने मानाभावः पचति पाकः करोति कृतिः इत्यादौ धात्वर्थ अवगम अविशेषेऽपि क्रियान्तराकांक्षा अनाकांक्षयोः दर्शनस्यैव मानत्वात् तदेव प्रमाणम् तथा च क्रियान्तर आकांक्षा अनुत्थापकता अवच्छेदकत्वं साध्यत्वं नाम किम् इति चेत् क्रियान्तर आकांक्षा अनुत्थापकता अवच्छेदकत्वम् इति पदं क्रियान्तरं नाम अन्या क्रिया क्रियान्तरं तस्य आकांक्षा क्रियान्तरस्य आकांक्षा अनुत्थापकता so that which does not produce an akanksha for a different kriya for another kriya is kriyantara akanksha anuthapakata eka kriya tu eka asti तत्र एकदेशः नाम एकः भागः साध्यः अन्यश्च सिद्धः यस्मिन् एकदेशे क्रियायाः यस्मिन् भागे क्रियान्तराकांक्षायाः अनुत्थापकता विद्यते so there where we do not feel the requirement of another kriya for completion akanksha always means for completion of meaning okay tadeva avachedakam so that is called sadhya ಸಾಧ್ಯ ರೂಪ ತದ್ರೂಪವತ್ವಂ ಅಸತ್ವಭೂತತ್ವಂ ಕ್ರಿಯೆ ಅನ್ನೋದು ಒಂದೇ ಪಚ್ ಎನ್ನುವ ಕ್ರಿಯೆ ಇದೆ ಪಚ್ ಇತಿ ಏಕಾ ಏವ ಕ್ರಿಯಾ ತಸ್ಯ ರೂಪದ್ವಯಂ ದೃಶ್ಯತೆ ಏಕಂ ಸಿದ್ಧರೂಪಂ ಅನ್ಯಚ್ಚ ಸಾಧ್ಯರೂಪಂ पच इति विक्लित्यनुकूलः यः व्यापारः तस्य द्वेधा भानं भवति एकं तु सिद्ध ति इति न पच इति धातुना एव व्यापारः उच्यते इति व्याकरणसम्मतः अतः पच इति धातुना यः व्यापारः उच्यते तस्य सिद्धरूपमपि भवति साध्यरूपमपि भवति यस्मिन् रूपे क्रियान्तराकांक्षा न उत्तिष्ठति तद्रूपं साध्यरूपम् इत्युच्यते तत् साध्यरूपवदेव असत्वभूतम् इत्युच्यते चादयो सत्वे असत्वं नाम अद्रव्यम् इत्यर्थः यत्र साध्यरूपम् अस्ति तदेव असत्वम् इत्यपि उच्यते सत्वं नाम द्रव्यं तत्र सर्वदा सिद्धक्रिया असत्वं नाम अद्रव्यं नाम क्रिया यद्द्रव्यं न तत्तु क्रिया इत्येव तत्र साध्यक्रिया भवति इति सिद्धक्रिया साध्यक्रिययोः भेदः ओके सर्वदा स्मर्तव्यं क्रिया द्विविधा सिद्धक्रिया साध्यक्रिया यत्र क्रियान्तरस्य आकांक्षा नास्ति सा साध्यक्रिया तिङन्तैः सर्वदा साध्यक्रिया उच्यते यत्र क्रियान्तरस्य अपेक्षा भवति सा सिद्धक्रिया कृदन्तैः सिद्धक्रिया उच्यते धातुना उक्तः व्यापारस्तु साध्यरूपः व्यापारः एतदेव आदाय असत्वभूतो भावश्च तिङ्पदैरभिधीयते इति वाक्यपदीयम् इति द्रष्टव्यम् सर्वत्र वाक्यपदीयस्य कारिकाः प्रमाणत्वेन उपस्थाप्यन्ते वैयाकरणैः अतः वाक्यपदीये किमुच्यते असत्वभूतो भावश्च तिङ्पदैरभिधीयते अत्र तिङ्पदैः इत्यस्ति कः अर्थः पद्यते अनेन अर्थः इति व्युत्पत्त्या पदशब्दः प्रत्ययपरः तिङः पदानि नाम प्रत्ययाः अत्र प्रत्ययाः इति टङ्कणदोषः तिङः प्रत्ययाः येभ्यः ते तिङ्पदाः इत्यनेन धातवः गृह्यन्ते even though the directly says tiңpada which would mean a tiङanta but the meaning which is desired by Vaiyakaranas here is a dhatu
because according to Vaiyakarana's, bhava or vyapara is expressed only by the dhatu, not by the pratyaya nor by the tinganta. Atayeva ting padaihi ityasya evam vyakhyanam kriyate. Okay, tingaha padani nama pratyayaha yebhyaha vidhiyante te ting padaha iti bahuvrihi. ting pada shabdena atra dhatuhu गृह्यते. धातुभिः भावः अभिधीयते. भावः नाम व्यापारः. कीदृशः व्यापारः? असत्वभूतः. तिङ्पदैः नाम धातुभिः असत्वभूतः नाम साध्यरूपत्वं. तदेव साध्यरूपवत् असत्वभूतम् इत्युक्तं. साध्यरूपवान् भावः नाम व्यापारः अथवा क्रिया अभिधीयते इति वाक्यपदीयेऽपि उक्तमस्ति. इति व्यापारस्य सामान्यं लक्षणं. व्यापारः नाम कः? भावनापरनाम, भावनाभिधानः, साध्यत्वेन अभिधीयमाना क्रिया. So action which is expressed as sadhya kriya is called vyapara. That is a kriya which does not necessitate the requirement of another kriya. Okay, so that is vyapara. And now, is this vyapara one or many? यथा अस्माभिः पूर्वमपि दृष्टम् आश्रितक्रमरूपत्वात् सर्वत्र क्रियायाम् अवान्तरक्रियाः भवन्ति. यथा पचति इति पच इत्यत्र एका क्रिया, किन्तु तत्र अवान्तरक्रियाः सन्ति. फुत्कारः, अधःसन्तापनं, ज्वालनम्, अधिश्रयणम्, उदकसेचनम् इत्यादि बह्व्यः अवान्तरक्रियाः भवन्ति. अयं च व्यापारः फुत्कारत्व, अधःसन्तापनत्व, यत्नत्वादि तत्तद्रूपेण वाच्यः. अत्र प्रश्नः इदानीं धातुना व्यापारः उच्यते इति. कथम् उच्यते? व्यापारत्वेन रूपेण उच्यते वा फुत्कारत्वादि रूपेण उच्यते वा? यथा घटः इत्यस्ति. घटः इति पदं, तेन घटपदार्थः वाच्यः. केन रूपेण वाच्यः? घटत्वेन रूपेण वाच्यः इति उच्यते. So this is all terminology which is commonly used. When we say the word ghata, we understand the padartha ghata as defined by the property of ghatatva. Okay. So ghatatva is the shakyatavachedaka. Shakti is the expressing, the power of a word to express a meaning is called Shakti. Okay. When we say Ghatapadasya Ghate Shaktihi, it means the word Ghata expresses the padartha called of pot. Okay. And this expression is through the property of Ghatatva. Ghatatva is the property which is associated with whatever padartha expressed by the term Ghata. The same Ghata, when you are referring to it as, say, a padartha, okay, then padarthatvena rupena vachyah bhavati na tu ghatattvena rupena. You can think of the same thing in different ways. Say when you are thinking of a cow, when you say gauhu, tatra gotvena rupena gauhu uchyate. Okay, so you are identifying a cow with the property of gotva. But when you say ayam prani, this is an animal, tada pranitvena rupena gauhu uchyate. The gau is identified as an animal with the property of pranitva and not with the property of gotva. So when you say prani, the shakyatavachedaka is pranitva and not gotva. Okay, even though it is still a cow, you are identifying it with the property of pranitva and not with gotva. Okay. Similarly, you can refer to it by, say, a different term, say vyaktihi. You are saying it is just any padartha. Then padarthatvena rupena athava vyaktitvena rupena gauhu uchyate na tu gotvena rupena. When you are identifying go as a padartha, you are attributing the property of padarthatva and not the property of gotva. So when you are saying ghata, ghatatva rupena ghatah vachyah. Idanim tu vyaparaha ityuchyate. Dhatuna vyaparaha uchyate. Kena rupena uchyate? Vyaparattvena rupena uchyate iti vaktavyam. As a general property of vyaparatva should be the identifier.
but that is not the case here. You do not have a general property of vyaparatva. Ayancha vyaparaha bhutkaratva adhasantapanatva yatnatvadi tattadrupena vachyaha. So the vyapara here is not identified as a general attribute of vyaparatva. Instead, each component kriya is expressed on its own. Okay. So udaharanam ghatapadena ghataha ghatatvarupena vachyaha ityatra ghatatva-dharmavachinnaha ghataha iti bodhaha. Pachidhatuna vyaparastu vyaparatvena rupena na bhavati. You are not identifying vyapara by the common property of vyaparatva. Apitu bhutkarattvadi tattadrupena. Each component vyapara is identified by its own property. Say bhutkaratva, adhasantapanatva, yatnatva, etc. Arthat बह्व्यः अवयवभूतक्रियाः धातुना उच्यन्ते इति दृष्टम्. क्रिया तु एका एव न. धातुना पचधातुना उच्यमानः व्यापारः एकः न. बह्व्यः अवयवभूतक्रियाः उच्यन्ते. ताः सर्वाः अपि पृथक् पृथक्तया एव वाच्याः, न तु समुदायरूपेण. यद्यपि पचति इत्यनेन एका क्रिया इत्युच्यते, तथापि सर्वेपि अवान्तरव्यापाराः तत्तद्रूपेण इव वाच्याः भवन्ति. यस् पचति इत्यादौ तत्तत् प्रकारकबोधस्य अनुभवसिद्धत्वात्. यतोहि सर्वे अपि अवान्तरक्रियाः पचति इत्यनेन गृह्यन्ते. यथा यदा कश्चित् चुल्लीं ज्वालयति तदापि पचति इति प्रयोगः भवति. यदि पात्रे तण्डुलं स्थापयति तदापि पचति इति प्रयोगः भवति. सा का क्रिया इति अस्माभिः ज्ञायते. We do identify the kriyas individually but refer to it as pach, paka kriya. Okay. So tattadrupena vachyah. Yasmin samaye yaha vyaparaha vaktrubuddhisthaha saha dhatuvachyo bhavati. So it purely depends on vivaksha. Vaktuhu buddhau yaha vyaparaha yasmin samaye asti saha dhatuna uchyate iti siddhantah. यथा पच इति धातुः अस्ति, तत्र पच धातोः प्रयोगः. यदा फूत्कारत्वेन रूपेण फूत्कारः वाच्यः. So at some times the word pachati refers to just lighting of the stove. फूत्कारः पुरातनकाले फूत्कारेण इव ज्वालनं भवति. इदानीं तु चुल्याः ज्वालनम् इति. यदा तेन रूपेण फूत्कारः वाच्यते, फूत्काराश्रयः कर्ता. अत एव देवदत्तः पचति इति प्रयोगः. तत्र व्यापारः फूत्कारः, तस्य आश्रयः कर्ता. देवदत्तः पचति. अन्य व्यापाराः, the other actions which may also be involved in cooking are not expressed by the dhatu now. अत तदाश्रयाणां कर्तृत्वं न भवति. So other vyaparas, for example the fire burning. Burning of fire is also an action which helps in cooking, but that is not expressed by the dhatu. When the usage is devadattaha pachati, phutkarattvena rupena yada phutkarah uchyate, tada tadashrayasya kartrutvam anyesham karanatvam. Ata eva devadattaha kashtaihi pachati iti prayogah. Kintu yada prajvalanatva rupena prajvalanam vachyam. Prajvalanam इति कश्चित् अवान्तरव्यापारः अस्ति. तस्य वक्तृविवक्षा यदा भवति, when the speaker wants to convey the particular अवान्तरव्यापार of prajvalana, burning, okay, तदा प्रज्वलनाश्रयः कर्ता. सः देवदत्तः न. प्रज्वलनं देवदत्ते नास्ति. the burning, काष्ठानि पचन्ति इत्यपि प्रयोगः अस्ति. the wood cooks, तत्र काष्ठानि पचन्ति इति प्रयोगः. तत्र काष्ठानां कर्तृत्वं कथं भवति? काष्ठगतः यः व्यापारः सः धातुना उच्यते इत्यर्थः. अत एव फूत्कारत्वादि तत्तद्रूपेण वाच्यः. विवक्षानुगुणं यं व्यापारं वक्ता उद्दिश्य पचधातोः प्रयोगं करोति, सः व्यापारः तेन धातुना उच्यते. So what it means is the dhatu pach does not convey
all vyaparas as a samudaya, even though the final bodha is that the individual vyaparas, the individual component actions are all conveyed by their individual identities when we use something like pach. Okay. Nacha nanarthata pattihi. एवं चेत् यदि व्यापारः भिन्नेन रूपेण भासते, कदाचित् फुत्कारत्वेन रूपेण, कदाचित् अधःसन्तापनत्वेन, कदाचित् प्रज्वलनत्वेन, तर्हि नानार्थः इति प्रयोगः। यथा हरिः इति शब्दः, तस्य कदाचित् विष्णुः इत्यर्थः भवति, कदाचित् सिंहः इत्यर्थः, कदाचित् कपिः इत्यर्थः भवति. The same word conveys different meanings. We call it a नानार्थक शब्द. Okay. So is pach a नानार्थक शब्द? पच इति नानार्थकत्वम् अस्ति वा न वा? कदाचित् फुत्कारः उच्यते, कदाचित् यत्नः उच्यते, कदाचित् अधःसन्तापनत्वम् इति चेत् नानार्थतापत्तिः इति चेत् न नानार्थकः न, even though it expresses all the different avantara vyaparas, it is not nanartha. Why? अत्रापि पच इत्यनेन भिन्नाः अवान्तर व्यापाराः उच्यन्ते, तथापि अयं नानार्थकः शब्दः न. किमर्थं? तदादिन्यायेन बुद्धिविशेषादेः शक्यतावच्छेदकानाम् अनुगमकस्य सत्वात्. तदादिन्यायः इति कश्चिन् न्यायः. पच धातोः नानार्थकत्वम् अनुभवसिद्धं न. We do not, even though we use pach to indicate the different avantara vyaparas, it is not nanarthaka. It is cooking. There is still, we understand it as a single meaning and not as different meanings. Okay. Why? He says tadadi nyayah. Tad yad bhavat ityadini sarvanama padani santi. यदा सः अश्वः इत्युच्यते तदा सः इति शब्देन किं ज्ञायते? अश्वः ज्ञायते. अश्वत्वेन रूपेण अश्वः तच्छब्दवाच्यः. यदा सः अश्वः इति प्रयोगः तदा अश्वत्वेन रूपेण अश्वः तच्छब्देन वाच्यः. यदा तु सा नदी इति प्रयोगः क्रियते नदीत्वेन रूपेण नदी तच्छब्देन उच्यते. तत्र सा इति तच्छब्दस्य कः अर्थः? नदी इत्येव अर्थः. नदीत्वेन रूपेण नदी उच्यते तच्छब्देन. तत् फलम् इति प्रयोगे फलत्वेन रूपेण फलं तच्छब्देन वाच्यम्. कॉपी पेस्ट क्रियते चेत् एवं भवति. बुद्धिः उपयोक्तव्या. फलत्वेन रूपेण फलं तच्छब्देन वाच्यं भवति. एवं सर्वत्र यद्यपि तच्छब्दः समानः तथापि तत्तद्रूपेण सः सः पदार्थः तेन शब्देन बुध्यते. कथं भवति? तच्छब्दः नानार्थकः वा? Is तच्छब्दः नानार्थकः? Does it have different meanings? No, it does not have different meanings. It actually does not have a single meaning of its own. So the meaning which is conveyed by tad depends on the word with which it is associated. So यद्यपि तच्छब्देन भिन्नानां पदानां समभिव्याहारे भिन्नाः अर्थाः उच्यन्ते तथापि तच्छब्दः नानार्थकः न. तत्र भिन्नानाम् अर्थानां तत्तद्रूपेण वाचकत्वे अपि तच्छब्दस्य नानार्थकत्वं नास्ति. This is the same with all sarvanamas. When I say aham, so it could mean me or it could mean anybody who is speaking. Okay, तत्तद्रूपेण तासां व्यक्तीनां वाच्यत्वे अपि अहं शब्दस्य नानार्थकत्वं नास्ति. कुतो नास्ति? तेषां सर्वेषाम् अर्थानाम् अनुगमकः avachedakarupaha buddhi visheshaha. So there is something in the buddhi which identifies different things with the same shabda, with the same tachabda. Excuse me, just one moment.
Sarvesham arthanam anugamakaha. So that which brings together all these meanings, or that which follows, anugacchati iti anugamakaha, that which follows or brings together all these meanings is a buddhi vishesha, something which is the work of the buddhi. Even though the word tad by itself can refer to different things, there is the buddhi vishesha which identifies different things in different contexts by the same word. That is what we call the Shakyatavachedaka. So the identifier there is a buddhi vishesha and not any particular meaning. Similarly, अत्रापि भूतकारात्वादीनां सर्वेषाम् अर्थानाम् अनुगमकस्य बुद्धिविशेषस्य सत्वात् यत्र यत्र पचति अथवा पच धातोः प्रयोगः क्रियते तत्र तत्र कः व्यापारः विवक्षितः इति बुद्धिविशेषेण ज्ञायते. Okay, so there is a buddhi vishesha which identifies all these things with the same vyapara which is told by pach. So even though भूतकारात्वादीनां तत्तद्रूपेण वाच्यत्वे अपि बुद्धिविशेषस्य सत्वात् पच धातोः नानार्थकत्वं नास्ति. आख्याते क्रियैकत्वव्यवस्था अपि अवच्छेदक बुद्धिविशेष्यैक्यम् आदायैव. आख्यातः इत्यस्ति. वस्तुतः आख्यातपदस्य बहुषु अर्थेषु प्रयोगः क्रियते. आख्यातः इत्युक्ते कः? धातुः. आख्यातपदेन धातुः उच्यते इति भट्टोजी दीक्षितस्य कौण्डभट्टस्य च मतं. प्रत्ययान्तं यथा तिङन्तं वा कृदन्तं वा आख्यातपदेन उच्यते इति नागेशः. तिङन्तमेव आख्यातपदेन उच्यते इति न्यायवार्तिककारः. तिङ् प्रत्ययः एव उच्यते इति नव्यनैयायिकाः मीमांसकाश्च. So some people say आख्याता refers to the dhatu. Some say it is to the pratyaya, ting pratyaya. Some say tinganta together, dhatu plus ting together is called akhyata. Some others say dhatu plus any pratyaya is called akhyata. So there are several ways in which they interpret, and they use a different interpretation to support their own siddhantas. So atra tu akhyata shabdena dhatuh vivaksyate. यतोहि आख्याते क्रियैकत्व व्यवस्था. क्रिया तो आख्याते अर्थात धातौ एव अस्ति इति वैयाकरण सिद्धान्तः. अतः अत्र आख्यातपदेन धातुः विवक्षितः कौण्डभट्टेन. आख्यातेन एका क्रिया प्रत्याय्यते इति भाष्यवचनमस्ति. आख्यातेन धातुना एका क्रिया प्रत्याय्यते, एका एव क्रिया उच्यते. यदि भूतकालत्वादि अवान्तरक्रियाः बह्व्यः तेन तत्तद्रूपेण उच्यन्ते तर्हि क्रियैकत्वव्यवस्था. आख्याते एका क्रिया इति भाष्योक्तव्यवस्था कथम् इति चेत् क्रियैकत्वव्यवस्था अपि अवच्छेदक बुद्धिविशेषैक्यम्. आख्याते नाम धातौ क्रियैकत्वव्यवस्था. क्रियायां धातुनोक्तक्रियायाम् एकत्वव्यवहारः. धातुना एका क्रिया उच्यते इति व्यवहारः कथम्? अवच्छेदक बुद्धिविशेषैक्यम्. अवच्छेदिका या अवच्छेदकः यः बुद्धिविशेषः. भूतकारत्वादीनां शक्यतावच्छेदकानां भूतकारत्वम् अधःसन्तापनत्वं यत्नत्वम् इत्यादि बहवः शक्यतावच्छेदकाः सन्ति. So there are different identifiers for each component kriya, but tesham sarvesham avachedakah, identifying all of them together as one is buddhi vishesha, a particular buddhi. Tadgatam ekatvam, sa buddhi visheshah ekah ityatah kriya eka ityuchyate. Even though it actually has several component particles, our buddhi construes them, brings them all together and portrays them as one ityeva arthah. Anyatha भूतकारात्वादीनां नानात्वेन एका क्रिया इति भाष्यव्यवहारः नोपपद्यते. अतः एका क्रिया इत्यत्र क्रियायाः एकत्वं न विवक्षितम्. It does not mean that there is only a single action. You can never say there is no single action. Whichever action you take, action by definition itself is multiple because there is a change which occurs with time. Okay, so there is no way you can identify a single action.
Any action is always divisible into component actions. अतः सर्वत्र एका क्रिया इति व्यवहारः बुद्धिगतम् ऐक्यम् आदाय न तु क्रियागतम् ऐक्यम् आदाय. उक्तं च वाक्यपदीये गुणभूतैः अवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते. वाक्यपदीये तृतीयकाण्डे क्रिया what is it called, kriya parichheda, that section regarding kriyas. Tatra chaturthah shlokah गुणभूतैः अवयवैः समूहः कश्चन समूहः अस्ति. कीदृशः समूहः? गुणभूतैः अवयवैः. गुणभूताः नाम प्रकारीभूताः विशेषणीभूताः. The word guna in this case does not refer to quality, it refers to something which is secondary. gaunam, upasarjanam, apradhanam ityarthah. Apradhanabhutaihi, those which are not pradhana, subsidiary. गुणभूतैः अवयवैः प्रकारीभूतैः. प्रकारः is again a visheshana which is not pradhana. Okay, so अप्रधानैः अवयवैः फुत्कारादिभिः अवान्तरक्रियाभिः उपलक्षितः समूहः स च कीदृशः? क्रमजन्मनां, क्रमेण पौर्वापर्येण जन्म नाम उत्पत्तिः येषाम्. You should remember this samuha is not like say vrikshanam samuha. When you say vrikshanam samuha, we bring together all trees in the same place. So that is what we call a samuha. But in this samuha, you cannot bring together say phutkaratva, adhishrayanatva and adhasantapanatva. First you have to do phutkara. First you light the stove, then you keep the vessel, then you add the water or you add the karma, and then you add the water. So you cannot bring them together at all. There is no point where they are all together. But still you call them as a samuha. Kramajanmanam पौर्वापर्येण उत्पत्तिः येषाम्. यद्यपि युगपत् एते सर्वे अवान्तरव्यापाराः न भवन्ति, क्रमशः एव उत्पाद्यन्ते, तथापि समूहः व्यापाराणां समुदायः बुद्ध्या प्रकल्पिता भेदः. बुद्ध्या नाम संकलनात्मक बुद्ध्या, by the intellect which brings them together. Even though they are separated by time, it is the intellect which brings them together. बुद्ध्या तेषां सर्वेषां प्रकल्पित अभेदः. प्रकल्पितः अभेदः नाम एकत्वम्. यद्यपि बह्व्यः क्रियाः सन्ति, भिन्नेषु समयेषु प्रवर्तन्ते, क्रमशः एव उत्पत्तिः भवति, तथापि एतेषां सर्वेषाम् अवान्तरव्यापाराणाम् एकत्वबुद्धिः अथवा अभेदः इति ज्ञानं कथं भवति? बुद्ध्या प्रकल्प्यते. बुद्ध्या प्रकल्पिता भेदः क्रिया इति व्यपदिश्यते, व्यवह्रियते. We refer to it as an action, but it is not one. It is always a samuha. A kriya is always a samuha. क्रमजन्मनां समूहः, किन्तु तत्र अवयवाः गुणभूताः अप्रधानाः, अत एव समूहस्य प्राधान्यम्. तच्च कथं भवति? बुद्ध्या अभेदः प्रकल्प्यते. एतेषु सर्वेषु अवयवेषु एकत्वप्रतीतिः बुद्ध्या क्रियते. तादृशस्य समूहस्यैव क्रिया इति नाम इति वाक्यपदीयम्. ओके, किमुक्तम् इति पुनः पश्यामः. एतावता चर्चितस्य भागस्य अयं सारः. धातुः फलस्य व्यापारस्य च वाचकः. अत्र फलशब्देन विक्लित्यादि पारिभाषिकं फलं विवक्षितम्. So the phala here refers to a paribhashika phala which is defined as तद्धात्वर्थ विशेषणत्वे सति अथवा तद्धात्वर्थ प्रयोज्यत्वे सति तद्धात्वर्थ जन्यत्वे सति तद्धात्वर्थत्वम् तदेव विक्लित्यादि. So this is the technical definition of phala, and such a phala is expressed by dhatu. धातुः फलस्य वाचकः. कीदृशस्य फलस्य वाचकः? एतादृशस्य फलस्य वाचकः. तत्र च विक्लित्यादि फलम्. व्यापारः भावना इति समानार्थकम्. तच्च किं भवति? कः व्यापारः? साध्यत्वेन अभिधीयमाना क्रिया.
So the definition of vyapara is sadhyatvena abhidhiyamana kriya. Sadhyatvam nama kim? Kriyantara akanksha anuthapakatvam sadhyatvam. That which does not generate the akanksha for another kriya is sadhya. So such kriya or action is expressed by the dhatu. Dhatuna sadhyatvena rupena kriya uchyate. Dhatuvachyaha vyaparaha. And now this vyapara is not one. Saha sarvada kramajanmanam bahunam avantara vyaparanam samudayah. So this vyapara which is expressed by the dhatu is always a collection of component actions. Avantara vyaparanam samudayah. Bahunam avantara vyaparanam samudayah. Techa kramajanmanah. So the avantara vyaparas always happen sequential. So the vyapara which is expressed by the dhatu is always a collection of sequential intermediate or component actions. Avantara vyaparanam tattadrupena vachyatvam asti. You will be able to identify each avantara vyapara on its own. Phutkaaratvena rupena adhasantapanattvena rupena tatsya tasya vyaparasyaiva vachyatvam bhavati. Tathapi etesham vyaparanam buddhya abhedah prakalpyate. Tasyaiva kriya iti vyavaharaha. Sa cha kriya eka. Yadyapi bahunam samudayah tathapi eka. So it is paraspara viruddham. It does have components. The components are identifiable individually, yet we refer to them together as one kriya. And that kriya is the one which is expressed by the dhatu. Any questions? Prashnaah santi va? Always when you are studying a Shastra Grantha, the ultimate aim is to understand each word of the Pankti. Pankti Patha is the ideal. That is what is always done during Shastra Dhyana. It is not understanding, just the bhavartha. Okay, I mean, it is not understanding just the bhava. You have to be any Shastra Grantha. The ideal is you should be able to understand each word of the sentence and explain why that word is there. Okay, whether we are studying Laghu Kaumudi or Bhushanasara, that is the ideal. But it is not perhaps possible at the first reading to do that. Okay, so why I do Pankti Patha is because of that. The ideal is we should be able to understand each word, but when you are studying a Grantha for the first time, it is not possible to understand each word. Okay? It is not possible, let me tell you. Don't worry, it is not possible to understand every Pankti of a Shastra Grantha at the first hearing. Okay? It requires many आवृत्ति. आवृत्त्या एव पंक्तिशः avagamanam siddhyati. Atayeva saraha. So for the first time, you should understand at least this much, what is given as sara. So we will go by each pankti. You should try to understand each pankti, but finally at least the sara you should be able to grasp at the first time. It is only when you keep reading it again and again that you will understand how each pankti will relate to it. Okay, so you should not be discouraged by the fact that the panktis seem rather difficult to understand. At this stage they will be. As long as you get the overall meaning, it is fine. But you should also not stop trying to understand the panktis, because that is where real shastrartha happens. Asattva bhutaha bhavaha. You have a question about that? Ashita? Yes. Yeah. Namaste. Can you hear me? Yes, I can hear you.
Yeah, this asattva bhuto bhavascha thing padairabhidhiyate. I didn't get it. So asattva bhutaha bhavaha. As I said, there is two things. One is sattva and the asattva. So asattvam nama adravyam. So that is sadhyatvena abhidhiyamanam. That is what he said. Sadhya. Tadrupavatvam asattva-bhutatvam. So asattva-bhutatvam is sadhya-rupatvam. So a kriya which is expressed as sadhya, that is without eliciting the akanksha for another kriya, is asattva-bhuta. Asattva-bhutaha bhavaha. Nama sadhya-rupena yaha bhavaha athava yaha vyaparaha sa eva kriya. So the Vakyapariya is just reiterating the fact that the dhatu expresses an asattva bhuta bhava, a vyapara which is in the form of asattva. Asattva means adravya, which in turn is synonymous with sadhya. So the vyapara which is expressed by the dhatu is such that it does not require another action for completion of its meaning. Kriyantara akanksha na bhavati dhatuna ukte vyapare ityarthaha. Any other questions? Okay. So we will read the karikas before we close this class. फणिभाषित भाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणं फलव्यापारयोस्तत्र फले तं यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् उत्सर्गोऽयं कर्म कर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमम् व्यापारो भावना सैवोत्पादना सैव च क्रिया कृण्यो कर्म कथापत्तेर्न हि यत्नोऽर्थ इष्यते किन्तूत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौ तिङां पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत् पाठमात्रेण युक्तमित्याकरे स्फुटं धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्यसंशयस्पष्टः तस्मादस्तु यथाकरम् अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना अन्यत्र शेषभावात्तु सा तथा न प्रकाशते फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे स घन्यादिष्वपि क्रमः साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः स घन्यादिनिबन्धनः सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम् यदि पक्षेऽपि वत्यर्थः कारकञ्चनन्यादिषु
अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता कृत्वोऽर्थाः क्त्वा तु मुन्वत्स्युः इति चेत् सन्ति हि क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात् भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं साधुत्वं तदभावेऽपि बोधो नेह निवार्यते श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। अग्रिमः वर्गः शुक्रवासरे सार्धत्रिवादने।